जायमानोऽन्नाङ्केतुषसा मेऽग्रे भागम् देवेभ्यो विदधाद्यायन् प्रचन्द्रमा स्थिरति दीर्घमायुः सुमङ्गलेयम् वधूरिमाकम् समेत पश्यता सौभाग्यमस्ये तत्त्वायासास्त्वम् विपरेतना। Wish you all happy and prosperous New Year. नूतन वर्षे सुख संतोष प्राप्तिरस्तु। नूतन वर्षे सर्वकार्य निर्विघ्नेन परिपूर्णता सिद्धिरस्तु। नूतन वर्षे देवाधिराजस्वामि कृपा कटाक्षफल सिद्धिरस्तु। नूतन वर्षे आयुरारोग्य अभिवृद्ध्यता फल सिद्धिरस्तु। नूतन वर्षे समस्त सन्मंगलानि भवन्तु तथास्तु।